ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघानशरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलखट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः स्मरणेन महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्
पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यं च्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः कवचस्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्
पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यं च्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटैरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् श्लोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करं सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः च स्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम्
अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटैरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करं सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः च स्मरणेनैव महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं
भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यं च्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन नित्यं पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणम् पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः स्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं
खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन्नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन्नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन्नित्यं राजभोगमवाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः च स्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात्
शशाङ्कशकरन्दलशोणितमहाबलवाप्नुयात् दशवारं पठेन्नित्यं पुत्रपौत्रप्रवर्धनम् सर्वश्रेष्ठं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणम् पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडित स्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलखट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्क
मनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरि मार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणं द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करं सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः कवचस्मरणेने महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलखट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरि
पञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालस्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूल खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकूलं यदि मुञ्चति मुञ्चति वामलतः इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेच्छोकं सर्वशत्रुनिवारणम् द्विवारं तु पठेन् नित्यं पुत्रपौत्रप्रवर्धनम् त्रिवारं च पठेन् नित्यं सर्वसम्पत्करं शुभम् चतुर्वारं पठेन् नित्यं सर्वरोगनिवारणम् पञ्चवारं पठेन् नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन् नित्यं सर्वदेववशङ्करम् सप्तवारं पठेन् नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठेन् नित्यम् इष्टकामार्थसिद्धिदम् नववारं पठेन् नित्यं राजभोगमवाप्नुयात् दशवारं पठेन् नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन् नित्यं सर्वसिद्धिर्भवेत् ध्रुवम् निर्बलो रोगयुक्तश्च महायध्यादिपीडितः कवचस्मरणेन महाबलवाप्नुयात् इति श्रीसुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुख हनुमत्कवचं सम्पूर्णम् अथ ध्यानं प्रवक्ष्यामि
नमामि श्रीं सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम् पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसम्प्रभं दंष्ट्राकरालवदनं भ्रूकुटीकुटीलेक्षणम् अस्यैव दक्षिणं वक्त्रं नृसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरं शूकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम् पूर्वं भयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम् जघानशरणं तस्यात् सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलखट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुं भिण्डिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम् प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यंच्युतमनैकविचित्रवर्णवक्त्रम् शशाङ्कशिखरं कपिराजवर्यं पीताम्बरामुकुटेरुपशोभिताङ्गम् पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मार्कटेन्द्रं महोत्साहं सर्वशत्रुहरं परम् शत्रुसंहर मां रक्ष श्रीमन्नापत् उद्धर ॐ हरिमार्कट मार्कट मन्त्रमिदं परिलिख्यति लिख्यति वामतलात् यदि नश्यति नश्यति शत्रुकुलं यदि